ग्रन्थालयः। अस्माकं नगरे एकः ग्रन्थालयः वर्तते। ज्ञानविज्ञानमन्दिरम् इति ग्रन्थालयस्य आख्या विद्यते। ग्रन्थालयः विशालः वर्तते। तस्य विविधाः विभागाः। प्रथमः विभागः वृत्तपत्राणाम् अस्ति। भिन्नासु भाषासु विद्यमानानि वृत्तपत्राणि प्रतिदिनं विश्वस्य वार्ताः प्रसारयन्ति। प्रभाते नगरजनाः वृत्तपत्राणां वाचनाय ग्रन्थालयम् आगच्छन्ति। द्वितीयः विभागः केवलं बालानां कृते अस्ति। अत्र तेषां कृते विपुलानि पुस्तकानि वर्तन्ते। पञ्चतन्त्रं, हितोपदेशः, वेतालकथाः इत्यादीनि पुस्तकानि बालाः पठन्ति, प्रमुदिताः च भवन्ति। केचन बालाः अत्र स्वाध्यायम् अपि कुर्वन्ति। ग्रन्थालये काव्यनाट्यकथादिकं बहुविधं साहित्यं भवति। प्रथितानां जनानां चरित्राणि तथा आत्मवृत्तानि अपि सन्ति। रघुवंशादीनि काव्यानि, शाकुन्तलादीनि नाटकानि रसिकान् आनन्दयन्ति। ग्रन्थालये प्राचीनानि हस्तलिखितानि विद्यन्ते। अत्र प्राचीनाः वेदाः, रमणीयानि रामायणादीनि काव्यानि, पवित्रा गीता च वर्तन्ते। ग्रन्थालयस्थाः विविधाः शब्दकोशाः, ज्ञानकोशाः, संस्कृतिकोशाः च अस्माकम् अक्षरं धनम् अस्ति। अत्र गणितखगोलादीनां विषयाणां विविधाः ग्रन्थाः, अध्यात्मविषये अपि विपुलाः ग्रन्थाः सन्ति। अधुना जनाः सूक्ष्मचित्रीकरणेन अतिप्राचीनान् ग्रन्थान् रक्षन्ति। तथा च विविधविषयाणां ज्ञानाय ग्रन्थालये सङ्गणकः अपि उपयुक्तः भवति। ग्रन्थालयं बहवः जनाः, छात्राः च आगच्छन्ति। सर्वे इष्टपुस्तकलाभेन मोदन्ते। ग्रन्थालये जनाः कोलाहलं न कुर्वन्ति। ग्रन्थालयः विद्यायाः मन्दिरम् एव। अतः ग्रन्थालयस्य रक्षणम् अतीव आवश्यकम्।